श्री ह्रीं क्लीं त्रिभुवनमहालक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्री ह्रीं क्लीं त्रिभुवनमहालक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्री ह्रीं क्लीं त्रिभुवनमहालक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्री ह्रीं क्लीं त्रिभुवनमहालक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्री ह्रीं क्लीं त्रिभुवनमहालक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्री ह्रीं क्लीं त्रिभुवनमहालक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्री ह्रीं क्लीं त्रिभुवनमहालक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्री ह्रीं क्लीं त्रिभुवनमहालक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्री ह्रीं क्लीं त्रिभुवनमहालक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्री ह्रीं क्लीं त्रिभुवनमहालक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्री ह्रीं क्लीं त्रिभुवनमहालक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्री ह्रीं क्लीं त्रिभुवनमहालक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्री ह्रीं क्लीं त्रिभुवनमहालक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्री ह्रीं क्लीं त्रिभुवनमहालक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्री ह्रीं क्लीं त्रिभुवनमहालक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्री ह्रीं क्लीं त्रिभुवनमहालक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्री ह्रीं क्लीं त्रिभुवनमहालक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्री ह्रीं क्लीं त्रिभुवनमहालक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्री ह्रीं क्लीं त्रिभुवनमहालक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ
अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्म्यै अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्म्यै अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्म्यै अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्म्यै अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्म्यै अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्म्यै अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्म्यै अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्म्यै अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्म्यै अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्म्यै अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्म्यै अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्म्यै अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्म्यै अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्म्यै अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्म्यै अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्म्यै अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्म्यै अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्म्यै अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्म्यै अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्म्यै अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्म्यै अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्म्यै अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं
प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ
महालक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन महालक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन महालक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन महालक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन महालक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन महालक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन महालक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन महालक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन महालक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन महालक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन महालक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन महालक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन महालक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन महालक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन महालक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन महालक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन महालक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन महालक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन महालक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन महालक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन महालक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन महालक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन महालक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुर धनं देहि देहि क्लीं ह्रीं
महालक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन महालक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन महालक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन महालक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन महालक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन महालक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन महालक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन महालक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन महालक्ष्मे अस्माकं दारिद्र्यनाशय प्रचुरधनं